शिव की महिमा अपरंपार है। शिव ही हैं जो हमें ध्यान और साधना का मार्ग सिखाते हैं। महादेव ने ही इस सृष्टि को 112 मार्ग बताए जिनका उपयोग करके कोई भी मुक्ति की राह पर चल सकता है। भगवान शिव सबकी मनोकामना पूर्ण करते हैं। सोमवार के दिन भगवान शिव की पूजा अर्चना का विशेष महत्व है। तो प्यारे भक्तों, भगवान शिव को प्रसन्न करने और उनकी अपार कृपा पाने के लिए आज हम आपको जो मंत्र बताने वाले हैं वह बहुत ही चमत्कारी है। अगर आप इस मंत्र का पूरा 108 बार नियमित रूप से जाप या श्रवण कर लेते हैं तो आपको शीघ्र ही लाभ मिल जाएगा। भगवान शिव हमेशा ही ध्यान में रहते हैं तो उनको प्रसन्न करना बहुत ही ज्यादा आसान है। सोमवार को भगवान शिव को जल अर्पित करना विशेष लाभकारी है। अगर आप किसी भी बीमारी से परेशान हैं, काम धंधा रुक सा गया है, धन की हमेशा ही कमी रहती है, तो आज से ही इस महामंत्र का श्रवण या जाप करना प्रारंभ कर देना। तो चलिए जीवन में शुभ परिणाम पाने के लिए महादेव के इस चमत्कारी मंत्र को सुन लेते हैं। आपको यह मंत्र 108 बार पूरा सुनना है, आधा अधूरा नहीं सुनना है। आप इस मंत्र को दिन या रात किसी भी समय सुन सकते हैं। घर, दुकान, रसोई घर, वाहन, कहीं भी इस मंत्र को अपने मोबाइल में चला देना है। सुनते सुनते आपके चेहरे पर एक अलौकिक चमक आ जाएगी। अगर आपको हमारा यह ज्ञानवर्धक वीडियो पसंद आए तो दिल से एक लाइक करके हमारे चैनल मंत्र का ज्ञान को सब्सक्राइब जरूर करें। कमेंट में हर हर महादेव लिखना न भूले। मंत्र इस प्रकार है। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च।
ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च
ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च
ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च
ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च
ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च
ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च
ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च
ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च महोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च